मुनित्रयं नमस्कृत्य तदुक्ते परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। हरिशब्दस्य प्रक्रिया दृष्टा गतपाठे। अग्रिमः इकारान्तः पुल्लिङ्गः सखी शब्दः। सखी शब्दात् सुप्रत्यये परे सखी सु इति स्थिते तत्र सूत्रम् अनङ् सौ। सख्युरङ्गस्य अनगादेशः स्यात् असम्बुद्धौ सौ परे। सखी शब्दस्य अनगादेशः विधीयते असम्बुद्धौ सौ, अर्थात् संबोधनस्य एकवचने अनगादेशः न भवति, प्रथमायाः एकवचने केवलम् अनगादेशः ङित् ङित्वात् ङिच्च इत्यनेन अन्त्यस्य स्थाने तत्र अकारस्यापि संज्ञा एवञ्च अन् इत्यवशिष्यते। अतः सखी स तत्र इकारस्य स्थाने अनगादेशे सखन् सखन् सु। अस्तु, सख्युः अङ्गस्य अनगादेशः स्यात् असम्बुद्धौ सौ परे। ङिच्च इति अन्तादेशः एवञ्च सखन् सु इति स्थिते। इदानीम् उपधा विधायकं सूत्रं प्रदर्श्यते। उपधायाः दीर्घः भवेत्, सखान् सखा इति रूपं भवेत्। अतः अत्र दीर्घः अपेक्षितः, तस्मात् उपधा संज्ञा विधायकं सूत्रं वर्तते अलोन्त्यात् पूर्व उपधा। अलः अन्त्यात् पूर्वः उपधा, अन्त्यात् अलः पूर्वः उपधा इत्यन्वयः। अन्त्यात् अलः पूर्वः वर्णः उपधा संज्ञः स्यात्। अस्मिन् उदाहरणे सखन् इत्यत्र अन्त्यः अल नकारः, तस्मात् पूर्वः वर्णः एवञ्च अन्त्यादलः पूर्वः वर्णः अत्र अकारः उपधा संज्ञः स्यात्। अकारः उपधा संज्ञां प्राप्नोति। एवं अन्त्यादलः राजन् इत्यत्रापि अकारस्य उपधा संज्ञा। एथ इति वर्तते चेत् एकारस्य उपधा संज्ञा। अन्त्यात् अलः पूर्वः वर्णः उपधा इति कथ्यते। उपधायाः दीर्घः अग्रिमेण सूत्रेण विधीयते। सर्वनामस्थाने च असम्बुद्धौ। नान्तस्य उपधायाः दीर्घः स्यात् असम्बुद्धौ सर्वनामस्थाने परे। सर्वनामस्थानम् इति पञ्च प्रत्ययानां संज्ञा सु औजस् अम् औट्, एते सर्वनामस्थान प्रत्ययाः। असम्बुद्धौ सर्वनामस्थाने परे इत्युक्तम्। एवञ्च सम्बोधनस्य एकवचने इदं सूत्रं न प्रवर्तते। असम्बुद्धौ सर्वनामस्थाने परे नान्तस्य उपधायाः दीर्घः, नकारान्तस्य उपधायाः दीर्घः। अत्र सुप्रत्ययः सर्वनामस्थानप्रत्ययः, सखन् इति नकारान्तं, नान्तस्य उपधायाः दीर्घः भवति। एवञ्च सखान् इति रूपं सिद्ध्यति। सखान् सु। यद्यपि अयम् इकारान्तः शब्दः, किन्तु एकवचने नकारान्तः भवति सखन् इति। राजन् शब्दः वर्तते, नकारान्तः एव। तत्र अस्य सूत्रस्य उदाहरणानि दृश्यन्ते। राजा, राजानौ, राजानः, राजानं, राजानौ।
सर्वत्र सर्वनामस्थाने परे दीर्घः अनेन सूत्रेण भवति। सखिशब्दे तु केवलं प्रथमायाः एकवचने एव दीर्घः, अन्यत्र अनेन सूत्रेण दीर्घः न भवति। किमर्थम्? अयम् इकारान्तः शब्दः, नान्तस्य एव दीर्घः विधीयते अनेन सूत्रेण। एवञ्च सखान् सु इति स्थिते अग्रिमं सूत्रम् अपृक्तसंज्ञाविधायकम् अपृक्त एकाल प्रत्ययः। एकाल प्रत्ययः यः सः अपृक्तसंज्ञः स्यात्। एकश्च असौ अल् च एकाल, अर्थात एकः एव वर्णः भवेत्। अल् इत्यनेन सर्वे वर्णाः गृह्यन्ते। एकश्च असौ अल् च इत्युक्तम्। एकः अल् यस्य सः इति न, तदा अन्यः अर्थः भवति। एवञ्च तदा बहवः वर्णाः भवितुमर्हन्ति। बहुव्रीहिः क्रियते चेत् एकश्च असौ अल् च एकाल, अर्थात एकः एव वर्णः। एकः एव वर्णः वर्तते चेत् सः, यदि एकः एव वर्णः सः प्रत्ययः चेत् तस्य अपृक्तसंज्ञा। अत्र सु इति प्रत्ययः वर्तते, एकः एव वर्णः अस्ति, उकारस्य इत्संज्ञा एवञ्च सु इति अवशिष्यते। अयम् एकाल प्रत्ययः। एकाल प्रत्ययः इत्यतः सु इत्यस्य अपृक्तसंज्ञा। अस्तु, यदि वर्णद्वयमस्ति अपृक्तसंज्ञा न भवति। किमर्थम्? एकः च असौ अल् च, एकः एव वर्णः भवेत्, सः प्रत्ययः भवेत्, तस्य अपृक्तः इति व्यवहारः। किमर्थम् इदम् उक्तम् इति चेत् अग्रिमे सूत्रे अपृक्तम् इति पदं वर्तते, अतः अपृक्तसंज्ञा विधायकं सूत्रम् अत्र प्रदर्शितम्। एवञ्च अग्रिमं सूत्रं हल्ङ्याभ्यो दीर्घात् सुतिसि अपृक्तं हल। हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल। कः अर्थः? हलन्तात् परं दीर्घौ यौ ज्ञापौ तदन्ताच्च परं सु ति सि इति एतत् अपृक्तं हल लुप्यते। अत्र हलन्तात् परम् इत्येकं निमित्तं, दीर्घौ यौ ज्ञापौ तदन्ताच्च परम् इति द्वितीयम्। अत्रापि दीर्घः यः गि, दीर्घः यः आक् इति पुनः अंशद्वयमस्ति। परं सूतीसि इत्येतत् अपृक्तं हल लुप्यते। प्रथमं हलन्तात् परम् इत्यस्ति। अस्मिन् उदाहरणे सखान् इत्यत्र अयं हलन्तः शब्दः, हलन्तात् परं सु प्रत्ययः अपृक्तः वर्तते। अत्र सु ति सि इति सम्पूर्णम् उक्तमस्ति, किन्तु अपृक्तम् इति उक्तत्वात् यदा एकः एव वर्णः अवशिष्यते प्रत्ययस्य, तदा एव अनेन सूत्रेण लोपः भवति। सु इत्यनेन अयं प्रथमायाः एकवचनप्रत्ययः गृह्यते। ति इत्यनेन तिङ् प्रत्ययः, तिप्तस्सि ति प्रत्ययः गृह्यते। सि इत्यनेन अपि तिङ् प्रत्ययः एव, तिप्तस्सि सिप्। मध्यमपुरुषः, मध्यमपुरुषैकवचनप्रत्ययः, प्रथमपुरुषैकवचनप्रत्ययः। ति प्रथमपुरुषैकवचनप्रत्ययः, सि मध्यमपुरुषैकवचनप्रत्ययः, सु सुप्रत्ययेषु प्रथमः। एते त्रयः प्रत्ययाः अत्र स्वीकृताः। सु ति सि इत्येतत् अपृक्तं यदा एतेषु एकः एव वर्णः अवशिष्यते, तदा तस्य वर्णस्य लोपः भवति। हलन्तस्य उदाहरणम् इदमेव। सखान् सु इति स्थिते हलन्तात् परं सु प्रत्ययः वर्तते,
अतः तस्य लोपः भवति। दीर्घौ यौ ञापौ इत्युक्तं। ञाप् इति पदेन अत्र ङी आप् इति छेदः। ङी पुनः आ। ङी इत्यनेन स्त्रीप्रत्ययाः गृह्यन्ते। तत्र ङीप् इति कश्चन वर्तते। एवं ङीष् इति कश्चन, ङीन् इति कश्चन। ङीप् ङीष् ङीन् त्रयः स्त्रीप्रत्ययाः। त्रिषु समानः अंशः ङी इति, अतः सूत्रे ङी इति उक्तम्। त्रयाणाम् अपि प्रत्ययानां ग्रहणम्। आप् इत्यनेन अपि स्त्रीप्रत्ययः एव गृह्यन्ते। टाप् इति एकः, डाप् इति कश्चन, एवं चाप्। त्रयः स्त्रीप्रत्ययाः टाप् डाप् चाप् इति। एतेषु समानः अंशः कः? आप् इति। त्रिषु अपि आप् इति अंशः वर्तते, अतः सूत्रे आप् इति पदं प्रयुक्तं। तेन त्रयः अपि प्रत्ययाः गृह्यन्ते। ञाप् इति पदेन एते षट् स्त्रीप्रत्ययाः, ञापौ इत्यनेन षट् स्त्रीप्रत्ययाः गृह्यन्ते। तदन्तात् अर्थात् स्त्रीप्रत्ययान्तात् अन्येपि सन्ति स्त्रीप्रत्ययाः, एतावन्तः एव न, किन्तु एते प्रत्ययाः अन्ते भवन्ति चेत् तदा ज्ञापन्ताः भवन्ति ते शब्दाः। दीर्घौ यौ ज्ञापौ तदन्तात्। ज्ञापन्तः शब्दः भवेत्, दीर्घः एव भवेत्, ह्रस्वः न भवेत्। कदा ह्रस्वः भवति? अग्रे अस्ति उदाहरणं, तदा स्पष्टं भवति। किन्तु दीर्घौ यौ ज्ञापौ तदन्ताच्च परं सूतीसि इत्येतत् अपृक्तं हल लुप्यते। उदाहरणं दर्शनीयं चेत् नदी शब्दः अस्ति। प्रत्ययस्य वर्णगणनम् अनुबन्धवर्णं त्यक्त्वा वा इति प्रश्नः कृतः। सत्यम्, अनुबन्धान् त्यक्त्वा, सर्वत्र केवलं प्रत्ययस्य इति न, सर्वत्र अनुबन्धान् विहाय एव व्यवहारः। अनुबन्धानां प्रयोजनम् अन्यत्। एवञ्च दा धातुः इत्युक्ते अनुबन्धसहितस्य न, दा इत्युक्ते तत्र यत् अनुबन्धनिवारणोत्तरम् इति दा इत्यस्ति तर्हि सः धातुः। एवञ्च सूत्रेषु सर्वत्रापि अनुबन्धरहितस्य एव प्रक्रियाकाले सर्वत्र अनुबन्धरहितः एव गृह्यते प्रत्ययः धातुः सर्वोऽपि। केवलं कदाचित् अवगमनार्थम् अनुबन्धेन सह निर्दिश्यते। सु इति उक्तं सूत्रे, सूतीसि। केवलं सु इति उच्यते चेत् कः प्रत्ययः इति न ज्ञायते, अतः सु इति उक्तम्। अन्यथा प्रक्रियाकाले तु अनुबन्धरहितः एव। अस्तु, इदानीं नदी शब्दः अस्ति, ईकारान्तः स्त्रीलिङ्गः। नदी शब्दः स्त्रीप्रत्ययान्तः, अतः प्रथमाविभक्तौ एकवचने नदी स इति स्थिते स प्रत्ययस्य लोपः भवति अनेन सूत्रेण। अत्र दीर्घौ यौ ज्ञापौ इत्युक्तम्। इदं ञन्तस्य उदाहरणं, नदी इति। दीर्घः ञन्तः शब्दः अयं, तस्मात् परं सु इत्येतत् अपृक्तं हल लुप्यते। एवम् आकारान्तः स्त्रीलिङ्गः रमा शब्दः वर्तते। रमा रमे रमाः, प्रथमायाः एकवचने सुप्रत्ययस्य लोपः भवति। किमर्थं? रमा शब्दः आबन्तः, आबन्तात् सुप्रत्ययस्य लोपः। दीर्घौ यौ ज्ञापौ, अत्र आपस्ति, आबन्तात् परं सु इत्येतत् अपृक्तं हल लुप्यते। एवञ्च
दीर्घौ यौ ञापौ तदन्ताच्च परम् इत्यस्य भागस्य उदाहरणानि स्त्रीलिङ्गप्रकरणे प्राप्यन्ते। अस्तु, एवञ्च हलन्तात् परं दीर्घौ यौ ञापौ तदन्ताच्च परं सूतीसि इत्येतत् अपृक्तं हल लुप्यते। एवञ्च सखान् सु इति स्थिते सकारस्य लोपे सखान् इति अवशिष्टम्। अत्र दलकृत्यं प्रदर्शितमस्ति। सूत्रस्थ दलानां किं प्रयोजनम् इति तत् पश्यामः। हल्ङ्याभ्यः किम् इति प्रथमं हल्ङ्याभ्यो दीर्घात् अनुबन्धः इत्युक्ते उदाहरणं किम्? अनुबन्धः नाम इत्संज्ञकाः वर्णाः। सु इत्यत्र उकारः अनुबन्धः, अर्थात् उकारस्य इत्संज्ञा अस्ति, अतः सः अनुबन्धः। इत्संज्ञा अण् इति प्रत्ययः, नकारस्य इत्संज्ञा अस्ति, अर्थात् नकारः अनुबन्धः। इत्संज्ञकाः वर्णाः अनुबन्धः इति व्यवह्रियन्ते। जस् प्रत्यये जकारः अनुबन्धः, अस् इत्यवशिष्यते। तर्हि सुप्रत्ययः सर्वदा अपृक्तसंज्ञां प्राप्नोति वा? आम्, सुप्रत्ययस्य सर्वदा अपृक्तसंज्ञा भवत्येव। लोपः भवति वा न वा इति अन्यः विषयः। रामशब्दः चेत् लोपः न भवति। किमर्थं? तदा हलन्तः अपि न, रामशब्दः ज्ञाबन्तोऽपि न, अतः लोपः न भवति। किन्तु प्रत्ययस्य अपृक्तसंज्ञा अस्ति एव। किन्तु ति सि अत्र तथा नास्ति, सर्वत्र अपृक्तसंज्ञा भवत्येव इति नास्ति। उदाहरणम् अग्रे एव वर्तते, तदा ज्ञायते। अस्तु, हल्ङ्याभ्यः किं? हलन्तात् ञन्तात् आबन्तात् सु इत्ययं लुप्यते इत्युक्तं। सूतीसि त्रयः अपि लुप्यन्ते इत्युक्तं। ग्रामणी शब्दः, ग्रामं नयति इति ग्रामणी। ग्रामणी शब्दः ईकारान्तः अस्ति, किन्तु अयं ञन्तः न, अर्थात् अत्र स्त्री प्रत्ययः कोऽपि नास्ति। नी इति धातुः, नयति नी, ग्रामं नयति इत्यर्थे अत्र क्विप् प्रत्ययः कृतः, तस्य लोपः जातः अस्ति। एवञ्च ञन्तः शब्दः न अयम् इत्यतः ग्रामणी शब्दात् सुप्रत्ययस्य लोपः न भवति। अतः प्रथमायाः एकवचने ग्रामणीः इति रूपम्। नदी शब्दश्चेत् लोपः भवति, नदी। ग्रामणी शब्दश्चेत् लोपः न भवति, ग्रामणीः। एवं लक्ष्मी शब्दः वर्तते, ईकारान्तः स्त्रीलिङ्गः। प्रथमायाः एकवचने लक्ष्मीः इति रूपम्। किमर्थं? लक्ष्मी शब्दः अपि ञन्तः न, तत्र स्त्री प्रत्ययः नास्ति, ई इति कश्चन कृत् प्रत्ययः। अतः यदि ञन्तः आबन्तः शब्दः न, तर्हि सुप्रत्ययस्य लोपः न भवति। तदर्थं हल्ङ्याभ्यः इत्युक्तं। हलन्तात् ञन्तात् आबन्तादेव सुप्रत्ययस्य लोपः। एवञ्च ग्रामणीः इत्यत्र लोपः न भवति। द्वितीयः प्रश्नः, दीर्घौ यौ ञापौ इति विशेषणं वर्तते। केवलं ज्ञाबन्तात् परम् इति न उक्तं, दीर्घौ यौ ञापौ तदन्तात् इत्युक्तं। दीर्घात् इति किमर्थम् इति चेत् निष्कौशाम्बिः। अत्र कौशाम्ब्याः, कौशाम्बी इति शब्दः दीर्घान्तः एव। कौशाम्बी इति देशस्य नाम। किन्तु अत्र समासः वर्तते, निर्गतः कौशाम्ब्याः। कश्चन कौशाम्ब्याः निर्गतः, सः निष्कौशाम्बिः। एवञ्च यद्यपि कौशाम्बी शब्दः ईकारान्तः वर्तते, ञन्तः अपि, किन्तु
तस्य समासे समासप्रक्रियाकाले ह्रस्वः भवति। अतः निष्कौशाम्बि इति रूपं सिद्ध्यति। इदानीम् अयं ञन्तः तथापि दीर्घः नास्ति अत्र। एवञ्च अत्र सुलोपः न भवति, सुलोपः न भवेत्, अतः दीर्घग्रहणं कृतं। दीर्घौ यौ ज्ञापौ इत्युक्तं। यदि दीर्घौ इति न उच्यते तर्हि निष्कौशाम्बिः इत्यत्रापि ञन्तत्वात् सोः लोपः स्यात्। अस्तु, अतः दीर्घौ यौ ज्ञापौ, दीर्घात् किं निष्कौशाम्बिः। इदं ञन्तस्य उदाहरणं दत्तम्। आबन्तस्य उदाहरणम् अतिखट्वः, खट्वाम् अतिक्रान्तः अतिखट्वः। अत्रापि खट्वा इति आबन्तः शब्दः, किन्तु समासकाले ह्रस्वः भवति, अतिखट्व इति रूपं सिद्ध्यति। यदि दीर्घग्रहणं न क्रियते तर्हि अधिखट्वशब्दादपि सोः लोपः स्यात्। अतः दीर्घग्रहणम् अपेक्षितं। दीर्घौ यौ ज्ञापौ तदन्तात् परम्। सूतीसि इति किं? सूतीसि एतेषां लोपः इति किमर्थम् उक्तम्? अन्येषां लोपः न भवति। अपृक्तः चेदपि अन्यस्य लोपः न भवति। उदाहरणार्थम् अभैत्सि, भिदु धातोः रूपमिदम्। अभैद् सु ईद्। अत्र यः सु इति वर्तते अयं विकरणप्रत्ययस्य लुङ्लकारे सिच् इति कश्चन विकरणप्रत्ययः। यथा भवति इत्यत्र शप् इति विकरणप्रत्ययः भवति, एवं भिदु धातोः लुङ्लकारे सिच् इति कश्चन विकरणप्रत्ययः भवति। सिच् प्रत्ययस्य सकारः अयं हलन्तात् वर्तते। अभैद् हलन्तः शब्दः, तस्मात् सकारः अस्ति। अयम् अपृक्तः अपि, तथापि अस्य लोपः न भवति। किमर्थं न भवति? सूतीसि एतेषामेव लोपः। अस्य अतः अस्य लोपः न भवति। इदानीं प्रश्नः भवितुमर्हति, अयं सिच् प्रत्ययः खलु, एवञ्च सि इत्यत्र अस्ति एव अत्रापि। सूतीसि एतेषां लोपः इत्युक्तम्। अयं सकारः अपृक्तः सिच् प्रत्ययस्य, सिच् प्रत्ययेपि सि इत्यस्ति। अतः सि इत्यनेन यथा सिप् सिपः ग्रहणम् इत्युक्तं तिङ् प्रत्ययेषु, तथा सिचः अपि ग्रहणं भवतु इति चेत् अस्य ग्रहणं न भवति। कथं ज्ञातं? तत्र काचित् परिभाषा वर्तते। का परिभाषा? सहचरित असहचरितयोः सहचरितस्य एव ग्रहणम् इति परिभाषा। कः अर्थः? अत्र इदानीं तिप् इति सु ति सि इति खलु अस्ति। अत्र ति सि अनयोः विषये मया पूर्वमुक्तं। ति इत्यनेन तिप् प्रत्ययः गृह्यते। तिप् प्रत्ययः तिङ् प्रत्ययेषु अन्तर्भवति। तिप्तस्सि। तत्र सन्देहः नास्ति। ति इति एकः एव प्रत्ययः, तिप् प्रत्ययः। पुनः सि इत्यनेन इदानीं सन्देहः उत्पन्नः, कस्य प्रत्ययस्य ग्रहणं? सि इति प्रत्ययद्वयमस्ति। सिप् प्रत्यये अपि सि इति वर्तते। सिच् प्रत्ययः विकरणप्रत्ययः कश्चन अस्ति, तत्रापि सि इत्यस्ति। एवञ्च सि इति प्रत्ययद्वये वर्तते। अतः कस्य प्रत्ययस्य ग्रहणम्? उभयोः ग्रहणम् उत एकस्य प्रत्ययस्य ग्रहणम्? एकस्य चेत् कस्य? तदा उच्यते
सहचरित असहचरितयोः सहचरितस्य एव ग्रहणम्। इदानीं सी इति केन सह पठितमस्ति? ति इत्यनेन सह सूत्रे पठितमस्ति। ति प्रत्ययः कीदृशः? तिङ् प्रत्ययः, तिप्। सी इति एकः तिङ् प्रत्ययः वर्तते, अन्यः विकर्ण प्रत्ययः वर्तते। इदानीं तिङ् प्रत्ययेन सहचरितत्वात् तिङ् प्रत्ययस्य एव ग्रहणं, न तु विकर्ण प्रत्ययस्य। सी इति ति इत्यनेन सह पठितः। ति प्रत्ययः तिङ् प्रत्ययः एव, अन्यः कोऽपि नास्ति। तेन सह चरितत्वात्, तेन सह पठितत्वात् सी इत्यनेनापि तिङ् प्रत्ययः एव गृह्यते, न तु विकर्ण प्रत्ययः। सहचरित असहचरितयोः तिङ् प्रत्ययः सहचरितः, विकर्ण प्रत्ययः असहचरितः। सहचरित असहचरितयोः सहचरितस्य एव ग्रहणम्, अतः तिङ् प्रत्ययस्य एव ग्रहणं भवति। तदेव उक्तमत्र पङ्क्तिः वर्तते। तिपा सहचरितस्य सिपः ग्रहणात् सिचः ग्रहणं नास्ति। तिप् तिङ् प्रत्ययः, तेन सहचरितस्य सिपः ग्रहणात्, सिप् अपि तिङ् प्रत्ययः, अतः तिपा सहचरितत्वात् तिङः सिपः एव ग्रहणम्, तस्मात् सिचः ग्रहणं न भवति। अतः अभैत्सीत् इत्यत्र सकारस्य लोपः नास्ति। अस्तु, प्रश्नः अस्ति वा अत्र? सहचरिता सहचरितयोः सहचरितस्य एव ग्रहणम् इति परिभाषायाः स्वरूपम्। अत्र सा परिभाषा न लिखिता, परिभाषाम् आश्रित्य इदं वाक्यमस्ति। अग्रे अपृक्तम् इति किम्? अपृक्तस्य एव लोपः इत्युक्तम्। एवञ्च एकः एव वर्णः भवेत्। यदि अपृक्तो न, तर्हि लोपः न भवति। उदाहरणार्थं बिभर्ति। बिभर्ति इत्यत्र भृ इति धातुः, तस्य बिभर बिभर्ति इति स्थिते लट्लकारः अयम्। अत्र ति इति प्रत्ययः अस्ति, अयं ति प्रत्ययः एव, किन्तु अत्र इकारस्य लोपः नास्ति। ति इति वर्णद्वयं वर्तते, अपृक्तः प्रत्ययः न। हलन्तः अस्ति, बिभर् इति हलन्तात् ति प्रत्ययः वर्तते, किन्तु अयम् अपृक्तो न। अतः अत्र प्रत्ययस्य लोपः न भवति। अपृक्तस्य एव लोपः, ति प्रत्ययः वर्तते चेत् लोपः इति न, अपृक्तः ति प्रत्ययः चेदेव लोपः। तस्मात् लोपे अकृते बिभर्ति इति रूपम्। अस्तु, अग्रे हल् किम्? भृञ् धातुः भरणार्थे अस्ति, भरणं पोषणम्। अत्र अग्रे हलन्तात् परौ परं दीर्घौ यौञ्यापो तदन्ताच्च परम् इत्यस्ति।
हल् लुप्यते इत्युक्तम् अपृक्तं हल् लुप्यते इति उक्तम् हल् इति किमर्थम् उक्तम् अचः लोपः न भवति उदाहरणार्थं बिभेद भिद् धातोः रूपं बिभेद अयम् अकारः ति प्रत्ययस्य स्थाने आगतः ति प्रत्ययस्य स्थाने आदेशः भवति अतः अत्र हलन्तात् परं बिभेद इति हलन्तः शब्दः तस्मात् ति प्रत्ययः अस्ति तिप्त्वम् अस्ति इति वक्तुं शक्यते किन्तु अपृक्तसंज्ञापि वर्तते एकः एव वर्णः अस्ति तथापि अयं हल् न किन्तु अच अतः अकारस्य लोपः न भवति तस्मात् बिभेद इति रूपम् एवञ्च हल् किं हलः लोपः इति किमर्थम् उक्तम् अचः लोपः न भवति प्रथम हल् किं हलन्तात् परम् इति उक्तम् हलन्तात् परम् इति किमर्थं वक्तव्यम् यदि हलन्तात् परम् इति न उच्यते तथापि प्रत्ययस्य लोपः भवत्येव केन लोपः भवति संयोगान्तस्य लोपः इति किञ्चित् सूत्रमस्ति उदाहरणार्थं राजन् सु इति स्थिते अत्र अन्ते संयोगः वर्तते नुसु संयोगः वर्तते संयोगान्तस्य लोपः अतः अन्त्यस्य सकारस्य लोपः भवत्येव तेन सूत्रेण तस्मात् अतः हल् ग्रहणं किमर्थम् हलन्तात् इति न उच्यते चेदपि प्रत्ययस्य लोपः भवति अतः हल् ग्रहणं व्यर्थं प्रथमः हल् ग्रहणं हलन्तात् सुप्रत्ययस्य लोपः इति यदुक्तं तद् व्यर्थम् इति चेत् न किमर्थं व्यर्थं न संयोगान्तस्य लोपः इति सूत्रं त्रिपाद्यां वर्तते असिद्धप्रकरणे अस्ति यदि संयोगान्तस्य लोपः इत्यनेन प्रत्ययस्य लोपः क्रियते तर्हि दीर्घः न स्यात् केन इदानीमेव एकं सूत्रम् अस्माभिः दृष्टं सर्वनामस्थाने च असम्बुद्धौ इति इदं दीर्घविधायकं सूत्रं षष्ठे अध्याये चतुर्थपादे वर्तते अतः संयोगान्तस्य लोपः इत्यनेन लोपे कृते लोपस्य असिद्धत्वात् राजन् इत्यत्र उपधादीर्घः न स्यात् यदि अनेन सूत्रेण लोपः क्रियते इदं सूत्रं षष्ठाध्याये प्रथमे पादे वर्तते इत्यतः लोपस्य सिद्धत्वात् उपधायाः दीर्घे नकारस्य च न उपधादीर्घः भवितुमर्हति नकारस्य लोपः न भवति न लोपः प्रातिपदिकान्तस्य इति सूत्रमपि सप्ताध्याये संख्या का अस्ति न लोपः प्रातिपदिकान्तस्य अपि असिद्धमेव न लोपः न स्यात् दीर्घः वक्तुं शक्यते किञ्चित् पूर्वमेव दीर्घः कर्तुं शक्यते अतः दीर्घः भवति किन्तु न लोपः न स्यात् न लोपः प्रातिपदिकान्तस्य इति सूत्रम् अष्टमे अध्याये न लोप विधायकं सूत्रम् अष्टमे अध्याये द्वितीयपादे सप्तमं संयोगान्तस्य लोपः इति सूत्रम् इतोपि उत्तरत्र अस्ति
अष्टमे अध्याये तदपि द्वितीयपादे एव अष्टमे अध्याये द्वितीयपादे त्रयोविंशतिः संयोगान्तस्य लोपः। अस्तु इदानीं संयोगान्तस्य लोपः इति सूत्रेण यदि लोपः क्रियते तत्तु त्रिपाद्यां परमस्ति, अतः असिद्धं न लोपः प्रातिपदिकान्तस्य इति सूत्रदृष्ट्या संयोगान्तस्य लोपः इति सूत्रम् असिद्धम्। अतः संयोगान्तस्य लोपः इति सूत्रेण सकारस्य लोपे कृते न लोपः प्रातिपदिकान्तस्य इति सूत्रं न प्रवर्तते। अन्ते नकारः नास्ति, न लोपः प्रातिपदिकान्तस्य सूत्रदृष्ट्या सकारः एव वर्तते, तस्मात् नकारस्य लोपः न स्यात्। तेन राजा इति रूपं न सिद्ध्यति प्रथमायाः एकवचने। अतः अत्र हल् इति पदम् अपेक्षितम्। हल् इति इदं सूत्रं तु षष्ठे अध्याये वर्तते, अतः इदं सूत्रं न असिद्धम् इत्यतः न लोपः प्रातिपदिकान्तस्य इति सूत्रं प्रवर्तते, अतः राजा इति रूपं सिद्ध्यति। एवञ्च प्रथम हल् किं हलन्तात् इति किमर्थम् उक्तं? राजा। न लोपादिः न स्यात्। आदिः इति अन्येषु उदाहरणेषु वक्तुं राजा इत्यत्र केवलं न लोपः एव, न लोपः न भवति। किमर्थं? संयोगान्तलोपस्य असिद्धत्वात्। संयोगान्तलोपः असिद्धः। अस्तु, हल्ङ्याभ्यो इत्यस्य विवरणं समाप्तम्। अत्र प्रश्नः अस्ति वा? इदानीं किं जातं? सखी शब्दस्य प्रक्रिया आरब्धा आसीत्। सखीस् सखन् अनङ्गीकृते सखन्स्, ततः दीर्घः सखान्स्, सुप्रत्ययस्य अनेन सूत्रेण लोपः सखान्। इदानीं न लोपः प्रातिपदिकान्तस्य लिखितं न लोपः इति अष्टमे अध्याये वर्तते। तेन सूत्रेण नकारस्य लोपे सखा इति रूपम् प्रथमायाः एकवचने। अस्तु, अग्रे सखी औ। द्विवचनम्। अत्र पुनः सूत्रमस्ति सख्युरसम्बुद्धौ। सख्युः अंगात् परं सम्बुद्धिवर्जं सर्वनामस्थानं निद्वत् स्यात्। इदम् अतिदेशसूत्रम्। निद्वत् इति उच्यते। यद्यपि प्रत्ययः नित् न, तथापि निद्वत् परिगण्यते। नित् चेत् यानि सूत्राणि प्रवर्तन्ते तानि सूत्राणि अत्रापि प्रवर्तन्ते। सख्युः अंगात् परं सम्बुद्धिवर्जं सर्वनामस्थानं, सर्वनामस्थान प्रत्ययस्य सम्बुद्धि प्रत्ययं विहाय, संबोधनस्य एकवचनं विहाय अन्ये सर्वनामस्थान प्रत्ययाः निद्वत् भवन्ति। अतः औ इति प्रत्ययः सर्वनामस्थान प्रत्ययः, तस्य निद्वत् भावः भवति। किं प्रयोजनम् इति चेत् अग्रिमं सूत्रम् अचो ञिनिति। ञिति निति च परे अजन्तस्य अंगस्य वृद्धिः स्यात्। इदानीम् औ प्रत्ययः नित्। किमर्थं? सख्युः असम्बुद्धौ इत्युक्तं। सर्वनामस्थान प्रत्ययः निद्वत् इति उक्तमस्ति, अतः औ प्रत्ययः नित्। अतः निति परे अजन्तस्य अंगस्य, सखी इति अजन्तम् अंगं, तस्य वृद्धिः भवति। अतः इकारस्य वृद्धिः औ एवञ्च सखौ।
सखौ औ एचोयवायावः सखाय औ सखायौ। अस्तु सखा सखायौ बहुवचने सखायः समाना प्रक्रिया जस् प्रत्ययस्यापि निद्वद्भावः अचो निरिति इत्यनेन वृद्धिः अतः सखायः। सखै खलु सखै कुत्र भवति सखायौ अत्र अस्ति खलु रूपं दत्तमस्ति कौमुद्यामेव सखा सखायौ ओ ऐ इति वा इ ऐ ओ मया सखौ इति लिखितमस्ति इति अस्तु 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 उत्तमम् इकारः वृद्धिस्य ऐ इति भवेत् अतः सखै इति लेखनीयम् सखै औ ततः एचोयवायावः सखाय औ सखायौ सम्यक् ततः निद् विषये नित् इति अतिदेशः नाम कः अतिदेशो नाम यः धर्मः नास्ति सः धर्मः अस्ति इति उच्यते चेत् अतिदेशः इदानीम् औ प्रत्ययः नित् न अर्थात् नकारः नकारस्य इत्संज्ञा नास्ति नकारः एव नास्ति प्रत्यये सु औ इत्येव प्रत्ययः एवञ्च नित् न अयं किन्तु निद्वत् भवति निद्वत् भवति नाम कः अर्थः नित् चेत् यत् प्रयोजनं नित् चेत् यानि कार्याणि भवन्ति तानि कार्याणि अत्रापि कर्तव्यानि इत्यर्थः अयमेव अतिदेशः गुरुवत् इति उच्यते चेत् कः अर्थः गुरुवत् पूज्यः नाम अयं गुरुः न किन्तु तद्वत् तत् अयं पूज्यः गुरोः यत् यत् क्रियते तत् अस्मै अपि कर्तव्यम् इति अर्थः लभ्यते एवं निद्वत् इत्यनेनापि अयमेव अर्थः यद्यपि अयं प्रत्ययः नित् न तथापि निति यानि कार्याणि तानि अत्र प्रवर्तन्ते इति अर्थः अस्तु अतः निद्वत् भावः सखा सखायौ सखायः प्रथमा विभक्तिः समाप्ता द्वितीया विभक्ति संबोधनं संबोधने संबोधनस्य एकवचने सख्युरङ्गात् परं सम्बुद्धिवर्जम् इति उक्तम् अतः सम्बुद्धेः निद्वद्भावः नास्ति एवम् अनङपि नास्ति तत्रापि असम्बुद्धौ इति उक्तमस्ति तस्मात् हरिशब्दवत् सखी हे हरे इति रूपं कृतम् एवं हे सखे इति रूपं सम्बुद्धौ अग्रे सखायौ सखायः हे सखायौ हे सखायः द्वितीया विभक्तिः एकवचनं सखायं पुनः निद्वद्भावः वृत्तिः एचोयवायावः सखायौ सर्वनामस्थानप्रत्ययाः समाप्ताः अग्रे जस् प्रत्ययः सखी अस्य इत्यवशिष्यते जस् प्रत्यये अत्र सर्वनामस्थानसंज्ञा नास्ति पञ्चप्रत्ययानामेव एवञ्च हरिशब्दवत् प्रक्रिया कर्तव्या हरिश अत्र इकारान्तः इति कारणेन किन्तु हरिशब्दस्य तु घिसंज्ञा आसीत् सखिशब्दस्य घिसंज्ञापि नास्ति अतः अग्रे हरिशब्दवत् रूपाणि न भवन्ति अत्र केवलं हरिशब्दे किं कृतं हरीन् इति कृतं पूर्वसवर्णदीर्घः सकारस्य नकारः एवम् अत्रापि पूर्वसवर्णदीर्घः सखीस् सकारस्य नकारः तदा सखीन् इति रूपम् अस्तु सखायं सखायौ सखीन् तृतीया भक्तिः सखी आ
हरिशब्दे हरिणा इति रूपं कृतं। किमर्थं? घिसंज्ञा अस्ति हरिशब्दस्य, अतः ना इति आदेशः भवति। किन्तु सखिशब्दस्य घिसंज्ञा नास्ति। किमर्थं घिसंज्ञा नास्ति? शेषो घि असखि इति उक्तम्। घिसंज्ञा विधायकसूत्रे असखि सखिशब्दं वर्धयित्वा इति उक्तमस्ति। घिसंज्ञा नास्ति इति कारणेन घिसंज्ञा निमित्तकानि कार्याणि सखिशब्देन प्रवर्तन्ते। अतः अत्र प्रत्ययः आ इत्येव यण्सन्धिः सख्या। अस्तु, सख्या सखिभ्यां सखिभिः तृतीया। चतुर्थी सखी ए सख्ये यण्सन्धिः, सख्ये सखिभ्यां सखिभ्यः। अग्रे पंचमी विभक्तिः सखी अस् प्रत्ययः यण्सन्धिः सख्यस्। इति स्थिते अग्रिमं सूत्रं ख्यत्यात् परस्य। खीति शब्दाभ्यां खीति शब्दाभ्यां ह्रस्व दीर्घयोः ग्रहणं। खीति इत्यत्र ह्रस्वः, खीति इत्यत्र दीर्घः। एवञ्च खीति शब्दाभ्यां खीति शब्दाभ्यां कृतयणादेशाभ्यां परस्य ङसि ङसोः अतः उच्स्यात्। अस्मिन् उदाहरणे सखी इत्यत्र खि इति अन्ते वर्तते, अतः खि शब्दः अस्ति अत्र। एवं पति शब्दः चेत् ति इति अस्ति अन्ते, अतः सः तिशब्दान्तः। एवं खि ति शब्दाभ्यां खीति अनयोः उदाहरणम् अग्रे प्राप्यते, तदा चिन्तयामः। खिति शब्दाभ्यां खीति शब्दाभ्यां कृतयणादेशाभ्यां, यणादेशः कृतः भवेत्। अस्माभिः यणादेशः कृतः सख्यस् इति। कृतयणादेशाभ्यां परस्य ङसि ङसोः अतः। सख्यस् इत्यत्र यः अकारः वर्तते, यणः अग्रे सख् एवं लिखामि तदा स्पष्टं भवति। सख्य यणि कृते सख्य इति रूपं। सख्यु सख्यु अस्। अत्र खिशब्दस्य यणादेशः कृतः, एवञ्च सख्यु इति जातं। तस्मात् अस् प्रत्ययः वर्तते। अयं ङसः ङसेः ङसेः इदं रूपं ङसि ङसोः अतः इत्युक्तम्। अकारः ङसेः अर्थ षष्ठी विभक्तिश्च ङस् प्रत्ययस्य। ङसि ङसोः अतः अकारस्य उत् स्यात् उकारः भवति। अस् इति वर्तते, अकारस्य उकारे उस् इति प्रत्ययः। सख्य उस् सख्युः। सख्युस् सख्युं सख्युः। अस्तु, खिति शब्दाभ्यां खीति शब्दाभ्यां कृतयणादेशाभ्याम्, आदौ यणादेशः भवेत्। सख्यु इति यणादेशे कृते परस्य ङसि ङसोः अतः अकारस्य उकारो भवति, अतः सख्युः। अस्तु, सख्युः सखिभ्यां सखिभ्यः पंचमी। षष्ठी पुनः सख्युः इत्येव। सख्युः सखी ओस् यण्सन्धिः सख्योः। सखी आम् नुडागमः भवति। सखी नाम नामी इति दीर्घः सखीनाम्। सप्तम्यां सखी ई इति प्रत्ययः। सखी ई इति स्थिते सूत्रम् औत्। ईदुद्भ्यां परस्य ङेः औत् स्यात्। सखी इति इकारः वर्तते, तस्मात् परस्य ङेः अयं ङी प्रत्ययः सप्तम्येकवचने, तस्य स्थाने औत् इति आदेशः। अतः सखी
औ यण् सन्धिः सख्यौ अस्तु एवञ्च सख्यौ सख्योः सप्तमी द्विवचनं सखीषु बहुवचनम् अत्र इदुभ्याम् इति लिखितमस्ति उत् इति किमर्थं तादृशम् उदाहरणमेव न लभ्यते खलु इति चेत् उकार अनुवृत्तिः उत्तरार्थ अग्रिमसूत्रे अपेक्षितम् अत्रापि अनुवृत्तमस्ति अस्मिन् सूत्रे उत् इत्यस्य प्रयोजनं नास्ति तादृशम् उदाहरणं न लभ्यते इदुभ्याम् इतः एव ह्रस्व इकारात् एव ङेः औद्भवति उकारात् ङेः औद्भवति इत्यस्य उदाहरणं नास्ति सख्यौ शेषं हरिवत् अग्रे शोभनः सखा सुसखा समासः कृतः शोभनः सखा सुसखा सुसखा सुसखी शब्दः सुसखी शब्दः अपि सखी शब्दवदेव रूपाणि प्राप्नोति शोभनः सखा सुसखा सुसखा सुसखायौ सुसखायः अनङ् सुप्रत्यये परे अनङ्सौ निद्वद्भावयोः आङ्गत्वात् तदन्तेऽपि प्रवृत्तिः अङ्गाधिकारे विद्यमानं कार्यं तदन्तेऽपि प्रवर्तते तस्य तदन्तस्य च इति उक्तं पदाधिकारे अङ्गाधिकारे च यानि कार्याणि तानि तदन्तस्यापि भवन्ति इदं कार्यद्वयम् अनङ्गादेशः पुनः निद्वद्भावः कार्यद्वयमपि अङ्गाधिकारे वर्तते अतः तदन्तेऽपि सखिशब्दान्तः चेदपि कार्यद्वयमपि भवति सुसखिशब्दः सखिशब्दान्तः अतः अत्रापि अनङपि अस्ति निद्वद्भावः अपि अस्ति तस्मात् सुसखा सुसखायौ इत्यादीनि रूपाणि किन्तु कश्चन विशेषः शेषो घि असखी इत्युक्तं सखी शब्दस्य घिसंज्ञा नास्ति इति उच्यते इदानीं प्रश्नः सुसखी शब्दः अस्ति अत्र सुसखी शब्दस्य घिसंज्ञा अस्ति उत न तदा उच्यते समुदायस्य सखी रूपत्वाभावात् असखी इति निषेध अप्रवृत्तेः घिसंज्ञा सूत्रे सखी शब्दस्य एव घिसंज्ञा निषिध्यते न तु सुसखी शब्दस्य अतः सखी शब्दस्य घिसंज्ञा न भवति चेदपि सुसखी शब्दस्य घिसंज्ञा अस्त्येव अतः सुसखी शब्दस्य घिसंज्ञा निमित्तकानि कार्याणि अपि भवन्ति एवञ्च रूपाणि कथं भवन्ति सुसखा सुसखायौ सुसखायः हे सुसखे हे सुसखायौ हे सुसखायः सुसखायं सुसखायौ सर्वनामस्थानं समाप्तं सुसखीन् तृतीया हरिणा घिसंज्ञा निमित्तकं कार्यं न अत्रापि भवति सुसखिना एवं रूपभेदः अस्ति अत्र सख्या इति सखी शब्दस्य सुसखी शब्दस्य सुसखिना सुसखिना सुसखिभ्यां सुसखिभ्यः तृतीया सुसखिभिः चतुर्थी हरये इति कृतम् अत्रापि सुसखये घिसंज्ञा निमित्तकं कार्यं सुसखये सुसखिभ्यां सुसखिभ्यः हरेः इत्यत्र यथा कृतं तथा सुसखेः सुसखेः सुसखिभ्यां सुसखिभ्यः सुसखेः सुसख्योः
हर्योः एवं सुसख्योः सुसखीनां हरौ सुसखौ सुसख्योः सुसखिषु हरिषु सुसखिषु इति रूपाणि खिसंज्ञानिमित्तकानि कार्याणि अपि भवन्ति इति विशेषः। अस्तु, अत्र दत्तं समुदायस्य सखीरूपत्वात् सखीरूपत्व अभावात् असखी इति निषेध अप्रवृत्तेः घिसंज्ञा सुसखिना सुसखये इत्यादि ङसिङसोः गुणे कृते कृतयणादेशत्वाभावात्। इदानीं कश्चन प्रश्नः अत्र कृतः, यण् सर्वदा भवत्येव खलु, किमर्थं यण् कृते एव इति उक्तमस्ति इति प्रश्नः कृतः। उत्तरम् अत्र अस्ति। ङसिङसोः गुणे कृते सुसखि शब्दात् ङस् प्रत्यये परे अथवा ङसि प्रत्यये परे घिसंज्ञा अस्ति इति कारणेन आदौ गुणः भवति। गुणः भवति चेत् यण् नास्ति। अतः कृतयणादेशत्वाभावात् यणादेशः न वर्तते इति कारणेन ख्यत्यात् परस्य इति सूत्रं न प्रवर्तते। अतः हरिशब्दे यथा पूर्वरूपं कृतं तथा पूर्वरूपे कृते सुसखेः इति रूपं हरेः इत्यत्र यथा तद्वत् सुसखौ हरौ इत्यादि। अस्तु, अग्रे एवं अतिशयितः सखा अतिसखा, अत्रापि एवमेव प्रक्रिया। अग्रे परमः सखा यस्य, बहुव्रीहि समासस्य उदाहरणं परमः सखा यस्य इति विग्रहे परमसखा प्रथमाविभक्तौ परमसखा परमसखायौ परमसखायः। अत्र प्रश्नः, अयं बहुव्रीहि समासः खलु, बहुव्रीहि समासे अन्यपदार्थस्य प्राधान्यम् एवञ्च सखिशब्दार्थः गौणः। अत्र गौणत्वे अनङ् निद्वद्भावः प्रवर्तते वा इति चेत् गौणत्वे अपि अनङ्नित्वे प्रवर्तेते, गौणत्वे अपि प्रवर्तेते, अत्र क्लेशो नास्ति। किमर्थं तत्र चर्चा कृता अस्ति अन्यत्र। एवञ्च गौणत्वे अपि अनङ्निद्वद्भावे प्रवर्तेते, अतः परमसखा परमसखायो परमसखायः इत्येव रूपाणि सुसखी शब्दवत्। अग्रे सखीम् अतिक्रान्तः अतिसखिः इति शब्दः। अत्र पश्यन्तु, अत्र सखी शब्दः न अयं, सखी शब्दः, ईकारान्त स्त्रीलिङ्ग सखी शब्दः। सखी शब्देन समासः, सखीम् अतिक्रान्तः, समासः इति कारणेन ह्रस्वः भवति, अतिसखी इति रूपं सिद्ध्यति। इदानीं प्रश्नः, अयमपि सखी शब्दः खलु, समासे कृते ह्रस्वः वर्तते, अतः सखी शब्दः जातः। अस्य अनङ् निद्वद्भावः इत्यादिकं भवति वा चेत् तत्सर्वं न भवति। किमर्थं? सखी शब्दस्य विषये उक्तम्। अयं तु सखी शब्दः एव, इदानीं द्रष्टुं सखी शब्दः एव अस्ति, किन्तु वस्तुतः अयं सखी शब्दः। तत्र काचित् परिभाषा अस्ति, अत्र परिभाषा अत्रैव वर्तते पुस्तके, लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य एव ग्रहणात् इति परिभाषा। प्रतिपदोक्तं लाक्षणिकम् इति द्विविधं। लक्षणप्रतिपदोक्तयोः सूत्रे अनङ्सौ इत्यादौ सखी शब्दः इति उक्तमस्ति। प्रतिपदोक्तः सः साक्षादेव सखी शब्दात् निद्वद्भावः, सखी शब्दस्य अनङ् इत्युक्तम्। अत्र यः सखी शब्दः वर्तते अतिसखी इत्यत्र, अयं साक्षात् सखी शब्दो न, ह्रस्वान्तः सखी शब्दो न, किन्तु
सूत्रस्य प्रवृत्त्या सखी शब्दः केनचित् सूत्रेण ह्रस्वः कृतः, अतः इदानीं सखी शब्दः जातः। अतः लक्षणस्य अर्थात सूत्रस्य प्रवृत्त्या अयं सखी शब्दः सिद्धः। एवञ्च द्विविधः शब्दः वर्तते, एकः सखी इत्येव ह्रस्वान्तः शब्दः, अन्यः सूत्रस्य प्रवृत्त्या ह्रस्वान्तः जातः। अनयोः कस्य ग्रहणम् इति प्रश्ने अतिसखी शब्दे यः सखी शब्दः वर्तते अयं लाक्षणिकः, अर्थात् सूत्रस्य प्रवृत्त्या सिद्धः सखी शब्दः। किन्तु इकारान्तः एव यः सखी शब्दः अस्ति ह्रस्वेकारान्तः सः प्रतिपदोक्तः। लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्य एव ग्रहणं। कयोः ग्रहणम् इति प्रश्ने, कस्य ग्रहणम् इति प्रश्ने प्रतिपदोक्तस्य एव ग्रहणं भवति। अतः अनंसौ सख्युरसंबुद्धौ इत्यत्र सर्वत्र सखी शब्दः एव गृह्यते, न तु सखी शब्दस्य ह्रस्वे कृते यः सखी शब्दः सिद्ध्यति तस्य ग्रहणं न। अतः अतिसखी शब्दस्य अनङपि नास्ति, निद्वद्भावः अपि नास्ति। तर्हि कथं रूपाणि भवन्ति? हरिशब्दवत् अस्य रूपाणि। हरिः हरि हरयः, अतिसखिः अतिसखी अतिसखयः इत्येवं रूपाणि। घिसंज्ञा तु अस्ति एव। अस्तु, सखीम् अतिक्रान्तः अतिसखिः। अत्र एकं वाक्यमस्ति, लिङ्गविशिष्टपरिभाषायाः अनित्यत्वात् न टच। इदं किमर्थम् उक्तम् इति चेत् समासान्तप्रत्ययः कश्चन अस्ति सखी शब्दस्य टच इति, सः प्रत्ययः न भवति। सखी शब्दस्य सः प्रत्ययः न, सखी शब्दस्य विधीयमानः प्रत्ययः। सखी शब्दस्य विधीयमानः प्रत्ययः सखी शब्दस्यापि भवतु। लिङ्गविशिष्टस्य प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति काचित् परिभाषा पूर्वम् उक्ता आसीत्। प्रातिपदिकं गृह्यते चेत् लिङ्गविशिष्टस्य अर्थात् लिङ्गबोधकप्रत्ययविशिष्टस्यापि ग्रहणम्। बालकशब्दात् किमपि कार्यम् उच्यते चेत् बालिकाशब्दस्य स्त्रीप्रत्ययविशिष्टस्यापि ग्रहणं भवति इति परिभाषायाः अर्थः। एवं सखी शब्दात् टच प्रत्ययः भवति इति स्वीक्रियते चेत् सखी शब्दस्यापि टच प्रत्ययः भवति इति अर्थः तया परिभाषया लभ्यते इति प्रश्ने उत्तरं दीयते लिङ्गविशिष्टपरिभाषायाः अनित्यत्वात्। लिङ्गविशिष्टा परिभाषा का? प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषा। तस्याः परिभाषायाः अनित्यत्वात् समासान्त टच विधायके सूत्रे सखी शब्दस्य ग्रहणं न भवति, केवलं सखी शब्दस्य एव। अतः अत्र टच प्रत्ययः नास्ति। टच प्रत्ययः भवति चेत् सख इति अकारान्तः शब्दः भवेत्, तथा न भवति इति। लिङ्गविशिष्टपरिभाषायाः अनित्यत्वात् न टच, अतः हरिवत् रूपाणि। इह अनङ्नित्वे न भवतः। किमर्थं? गोस्त्रियोः इति ह्रस्वत्वेन। अतिसखी शब्दे ह्रस्वः गोस्त्रियोः इति सूत्रेण, एवञ्च गोस्त्रियोः इति सूत्रस्य प्रवृत्त्या ह्रस्वः जातः इति ह्रस्वत्वेन सखी शब्दस्य लाक्षणिकत्वात्, लक्षणस्य सूत्रस्य प्रवृत्त्या ह्रस्वः सिद्धः इत्यतः अयं लाक्षणिकः शब्दः। लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य एव ग्रहणं भवति। अतः यः ह्रस्वेकारान्तः सखी शब्दः तस्य एव अनङ् निद्वद्भावः च, न तु लाक्षणिकस्य अतिसखी सदृशशब्दस्य। एवञ्च अस्य हरिशब्दवदेव रूपाणि। अस्तु, इति सखी शब्दस्य प्रक्रिया समाप्ता। अग्रे
इकारान्तः पुल्लिङ्गः पतिशब्दः। प्रश्नः अस्ति वा? एवञ्च कति शब्दाः दर्शिताः? आदौ सखिशब्दः उक्तः, ततः परं समासे किं भवति इति दर्शितम्। अतः एव सुसखी शब्दः, एवम् अतिसखी शब्दः, पुनः परमसखी शब्दः, ततः अन्ते सखी शब्दस्य समासः सखीमतिक्रान्तः अतिसखी शब्दः। अतिसखी शब्दः द्विविधः दर्शितः। सखी अतिशयितः सखा अतिसखी, सखीमतिक्रान्तः अपि अतिसखी, अर्थभेदः वर्तते। रूपं समानं दृश्यते अतिसखी इति प्रातिपदिकरूपं, प्रक्रियायामपि पुनः रूपभेदः भवति। अस्तु, प्रश्नः अस्ति वा? अस्तु, तर्हि समापयामः। अवगमनार्थं किञ्चित् मन्देन गन्तुं शक्यते वा? वेगेन भवान् गच्छति इति भाति इति। अस्तु, एतावता किञ्चित् अभ्यासः जातः इति कारणेन किञ्चित् शीघ्रं गच्छन् अस्मि, अन्यथा न समाप्येत इति। यदि वेगकारणेन क्लेशः भवति तर्हि किञ्चित् मन्दं वक्तव्यम्। अस्तु, किन्तु यदि उक्तमस्ति यदि लिखन्ति प्रक्रिया किञ्चित् लिखन्ति चेत् रूपाणि कथं भवन्ति इति तदा ज्ञायते। यतः पुस्तके कुत्रापि न लभ्यते सर्वाणि रूपाणि, प्रसिद्धरूपाणि एव लभ्यन्ते। सखिशब्दस्य रूपाणि भवन्ति, अतिसखिशब्दस्य रूपं कथम् इति अत्र एकं वाक्यं भवति, सर्वाणि रूपाणि न भवन्ति। अतः लिखित्वा स्थापयन्ति चेत् तदा स्पष्टं भवति। अस्तु, मङ्गलम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।